హే కృష్ణ. శ్రీమన్నారాయణీయం దశకం నంబర్ 2, 1-10 శ్లోకాలు. సూర్యస్పర్ధి కిరీటమూర్ధ్వతిలకత్ ప్రోద్భాసి ఫాలాంతరం కారుణ్యాకుల నేత్రమాత్రహసితోల్లాసం సునాసాపుటం గండోజ్జన్మకరాభకుండలయుగం కంఠోజ్వలత్కౌస్తుభం त्वद्रूपं वनमाल्यहारपटल श्रीवत्सदीप्रं भजे केयूराङ्गदकङ्कणोत्तममहारत्नाङ्गुलीयाङ्कित श्रीमद्बाहुचतुष्कसङ्गतगदा शङ्खारिपङ्केरुहां काञ्चित् काञ्चन काञ्चिलाञ्छता लसत् पीताम्बरालम्बिनी आलम्बे विमलाम्बुजज्युतिपदा मूर्तिं तवार्तिच्छिदं यत्रैलोक्यमहीयसोऽपि महितं सम्मोहनं मोहनात् कान्तं कान्तिनिधानतोऽपि मधुरं माधुर्यधुर्यादपि सौन्दर्योत्तरतोऽपि सुन्दरतरं त्वद्रूपमाश्चर्यतोऽपि आश्चर्यं भुवनेन कस्य कुतुकं पुष्णाति विष्णो विभो तत्तादृङ्मधुरात्मकं तव वपुः सम्प्राप्य सम्पन्मयी सा देवी परमोत्सुका चिरतरं नास्ते स्वभक्तेष्वपि एतान्या बत कष्टमच्युत विभो त्वद्रूपमानोज्ञकप्रेमस्थैर्यमयाद चापबलात् चापल्यवातोदभूत् लक्ष्मीस्तावकरामणीयक हृतैवेयं परश्वस्थिरेति अस्मिन्नन्यदपि प्रमाणमधुना वक्ष्यामि लक्ष्मीपते ये त्वद्यानुगुणानुकीर्तनरसा सक्ता हि भक्ता जनाः तेषेषा वसति स्थिरैव दयितप्रस्तावदत्ताधरा एवं भूतमनोज्ञता नवसुधा निष्यन्दसन्दोहनं त्वद्रूपं परिचिद्रसायनमयं चेतोहरं शृण्वतां सज्जप्रेरयते मतिं मदयते रोमाञ्चयत्यङ्गकं व्यासिञ्चत्यपि शीतभाष्पविसरैः आनन्दमूचोद्भवैः एवं भूततया हि भक्त्यभिहितो योगस्य योगद्वयात् कर्मज्ञानमयाद् भृशोत्तमतरो योगीश्वरैर्गीयते सौन्दर्येकरसात्मके त्वयि खलु प्रेम प्रकर्षात्मिका भक्तिः निःश्रममेव वपुषपुरुषैः लभ्या रमावल्लभा निष्कामं नियतस्वधर्मचरणं यत्कर्मयोगाभिधं तद्दूरे च फलं यदौपनिषदज्ञानोपलभ्यं पुनः तद्व्यक्ततया सुदुर्गमतरं चित्तस्य तस्माद्विभो त्वत्प्रेमात्मकभक्तिरेव सततं स्वादीयसी श्रेयसी अत्यायासकराणि कर्मपटलानि आश्चर्यनिर्यन्मलाः बोधे भक्तिपथेऽथवापि उचितताम् आयाति किं तावता क्लिष्ट्वा तर्कपथे परं तव वपुः ब्रह्माख्यमन्ये पुनः चित्ताधृत्वमृते विचिन्त्य बहुभिः सिद्ध्यन्तजन्मान्तरैः त्वद्भक्तिस्तु कथारसामृतझरी निर्मज्जनेन स्वयं सिद्ध्यन्ति विमलप्रबोधपदवीम् अक्लेशतस्तन्वती सज्जसिद्धिकरी जयत्ययि विभो तैवास्तु मे त्वत्पदप्रेम प्रौढिरसाधृता धृततरं वातालयाधीश्वरा। श्रीकृष्णाय परब्रह्मणे नमः। नारायण अखिलगुरो भगवन् नमस्ते।